ఓం శ్రీ గురుభ్యో నమః. హరిః అద పంచదశోऽధ్యాయः. పురుషోత్తమయోగः. శ్రీభగవానువాచ ఊతమూలమదశ్రాగम् అశ్వత్థంగారుహద్వయం ఛందాసి యస్య పర్ణాని యస్సం వేద స వేదవిద్ అదశ్రోత్సంసారశిషాలా గుణప్రవృత్తా విషయప్రబాలా అదశ్య మూలాని సంగలాని कर्माणि वृत्ते मनुष्यलोके न रूपनश्चेतगरो वदन्ते ज्ञातो न चायम् पुरुषम् प्रवृत्ता अश्वत्थमेनं त्रिविधूढमूलम् पृच्छत्वेव चित्वा कथम् वदन् भक्तैमादितज्ञम् यस्मिन् विकारोवर्तन्ति भूयः त्वमेव चाह्यम् पुरुषम् प्रवृत्ते यदप्रवृत्ते विष्टा पुराणी निर्माणमोहान सङ्गदोष अध्यात्मनित्यानुवृत्तकार्मा गन्धर्वयुक्ता हृत्प्रसञ्चत् गच्छन्ति मूढा परमाभियन्दत् न्यदर्भासयदे सूर्यो न शशाको न पावकः यद्अंसुतत्वन्दे तत्त्वा न परमं मम ममेमांशो विवलोके जीवभूतः सनातनः मनश्यश्मानि प्रियाणि प्रकृतिस्थानि गच्छति शरीरम् यदवाप्नोति यच्च भूत्वा पुरीशरः ग्रही वैराणि संव्यानि वायुर्गन्धानि वाशया श्रोत्रचक्षुस्पर्शनम् च रसनं घ्राणेव च अधिष्ठाय मनश्चायम् विषयानुदसेवदे उन्नतं सिदं भावि पुञ्जानं बाहुनाविदम् निगूढानानुपश्यन्ति पश्यन्ति ज्ञानदृष्टिरः यदज्ञो नो विनश्यैनम् पश्यन्त्यात्मन्यपस्थितम् यदज्ञानो अज्ञानो ज्ञानम् पश्यन्त चेतसः यदादित्युदम् तेजो जलद्भासेविदम् यस्मिन्नंसि यच्चग्नौ तत्तेजोदिष्टिकामकम् गामाविश्य च भूतानि धारयामनमोदसा उष्णामि जौषि सर्वा सोमो भूत्वा साधः अहम् वैशानलो भूत्वा प्राणिनां प्राणः प्राणां प्राणसमायुक्तः प्रजामन्यं चतुर्विधम् सर्वस्य साहं सुरसंज्ञविष्णु मन्दस्मिविज्ञानं भोजनं च वेदेषु सर्वे वेदवेद्यो वेदानुवृत्ते वेद चाहम् द्वामिमौ पुरुषौ लोके शरशास्त्रे एव च शरः सर्वाणि भूतानि षोडशोऽसुरमुच्यते उत्तमं पुरुषस्तन्या परमात्मेन मानः यो यो विक्रमाविश्य दत्वन्दे ईश्वरः यस्मात् सर्वधीरोऽहम् अक्षरात्मनोत्तमः अदोऽस्मि लोके वेदे च द्विविधं पुरुषोत्तमः यो मामेवडसम्भूतो जानामि पुरुषोत्तमम् स सर्वविघ्नजनिमा सर्वभावेग भारत इति मुक्तो शास्त्रम् इदमुक्तं भयानव एतभुक्त्वा बुद्धिमान् च कृतकृत्यस्य भारत। ॐ तत्सत् इति श्रीमद्भगवद्गीतास्तु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णावतारसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।